अस्याम ईपीजी पाठशालायां भवतां स्वागतम। मम नाम डॉक्टर देवेंद्र प्रसाद मिश्रा। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य वेद विभागे अहम सहायकाचार्योऽस्मि। इतः पूर्वम् अथर्ववेदस्य रोहित सूक्तस्य विषये भवता सम्यक्तया सर्वं पठितम्। इदानीम् एतस्मिन् पाठे भवान् अथर्ववेदस्य कुन्ताप सूक्तोक्त मंत्राणां तत्रोपवर्णितानां विषयाणां च अध्ययनं करिष्यति। ऋग्यजुस्सामाथर्व संज्ञकाश्चत्वारो वेदाः सन्ति। ऋग्वेदो होतुः पुरोधसः तदनुयायिनां च धर्ममाख्याति। यजुर्वेदो अध्वर्योः पुरोधसः तदनुयायिनां च धर्मम् आख्याति। तथा च सामवेदः उद्गातुः पुरोधसः तदनुवर्तिनां च धर्मम् आख्याति। अथर्ववेदोऽयं पुरोहितश्च ब्राह्मणस्तथा च तत्संबंधी कर्तव्यञ्चोपदिशति। पौरोहित्यं शान्तिक पौष्टिकानि नृपाणाम् अथर्ववेदेन कार्येत। शान्त पुष्ट्याभिचारार्था एक ब्रह्मार्गाश्रयाः क्रियन्ते अथर्ववेदेन त्रय्येवात्मीय गोचराः। विष्णु पुराणे श्लोकेऽस्मिन् राज्ञां संपूर्णं कर्मकाण्डं पुष्टिकर्माणि शान्तिकर्माणि च अथर्ववेदेन कारयेत्। तथा यज्ञीय ब्राह्मणोऽपि सर्वो विधि रथर्वोक्तानुसारेण विधेय इति स्मारयति। सायणाचार्यस्य अथर्वभाष्य भूमिकायां द्रष्टव्यम्। यद्रिचैव हौत्रं क्रियते यजुषाध्वर्यवं साम्नोद्गीतं व्यारब्धा त्रयीविष भवति। अथ केन ब्रह्मत्वं क्रियते इति त्रय्या विद्येति ब्रूयात् इति। अग्नि वेदेन होता करोति। यजुर्वेदानध्वर्युः सामवेदेन उद्गाता तथा च सर्वैर्ब्राह्मणा इति। यद्यपि अथर्ववेदे अस्मिन् सर्वप्रकारकेषु विशेषेषु वस्तुषु च संसारोत्पत्ति संबंधी सामर्थ्यं संक्रामयति, तथापि आभिचारिक मंत्राणां बाहुल्यं दरीदृश्यते। कुन्ताप सूक्तस्य परिचयः। अथर्ववेदस्य शौनकीय शाखायां 20 काण्डे 27+ सूक्ते कुन्ताप सूक्तं वर्णितः पठितः वा। देवता इन्द्रः ऋषिः अथर्वा खिल सूक्तं। द्वादशाह्यागस्य पृष्ठभागस्य 6 दिने एतेषां मंत्राणां पाठः पठ्यते। खिल नाम्ना प्रसिद्धा सूक्तमेतत् इन्द्रादिदेवानां प्रशंसायाम् एते मंत्राः पठिताः सन्ति। कर्मठ नृपस्य प्रशंसा अत्र दृश्यते। तस्य पार्श्वे 60,090 वीराणां संख्या वर्तते। एते वीरा योद्धारः आसन्। नृपाः दानशीला रपि भवन्ति स्म। यथा मामः ऋषये 100 निष्कान् स्वर्णमुद्राः 10 संख्यकानि स्वर्णाभरणानि शतत्रयमश्वाः तथा 10,000 गावः दाने नृप ददाति स्म। नृपस्य 20 उष्ट्राः रथवाहकाः आसन्। यथा तस्य रथं द्विलोकस्य स्पर्शयितुं गच्छति स्म देवतुल्योऽयं नृपः इति बुद्ध्या जनाः तं स्तुन्वन्ति स्म। स्तोत्रिकाराणां जनानां पार्श्वे मंगलप्रदानि गृहाणि सन्ततयः गवादि पशवश्च आसन्। यथा सः सर्वविधिना सम्पन्नो आसन्। प्रजाः सुखेन भयेन च निवसन्ति स्म। रात्रौ गुप्तचराः सर्वत्र विचरन्ति स्म। परिस्थितिं ज्ञानाय तस्य राज्ये प्रजा गोवंश पुत्र पौत्र धन धान्य विद्या प्रभृतिभिर्धनैः सम्पन्नाः आसन्। गावः सवत्साः मंगलप्रदाः स्वस्थाः दर्शनीयाः
चासन गोपालका सुखिनश्चासन शत्रूणां चौराणांच सर्वत्र ह्रासः दृश्यते स्म। नृपस्तुति परकानि भद्रवाक्यानि सदा शृणोति स्म। प्रजाजना सुखेन निवसन्ति स्म। कुन्ताप सूक्तस्य महत्त्वं दार्शनिक विचारधाराश्च। कुन्ताप सूक्तमथर्ववेदस्य शौनक शाखायाः 20 काण्डे पठितं वर्तते। जनानां सम्यक् हिताय सूक्तमेतदति महत्त्वपूर्णमस्ति। मानव जीवनस्य नृपस्य शासनस्य च कृते अस्य महती आवश्यकता वर्तते। अस्य सूक्तस्य पठनेन ज्ञातं भवति यत् नृपतेः तत्कालीनाः सर्वविध सम्पन्नाः शक्तिशालिनः प्रजाहित चिन्तकाश्चासन्। अर्बुदस्य दातार केचित् वर्तन्ते स्म। तेषां राजधानी देवराजस्य अमरावत्याः स्पर्धां कर्तुं वाञ्छति स्म। नृपतये शतं निष्कान् स्वर्ण निर्मिताः मालाः शतत्रयम् उष्ट्राः पशवः सहस्राणि गोधनानि च दातारो वर्तन्ते स्म। अनेन तेषाम् उदारता प्रकटीभवति स्म। नृपतयः विश्वजनीनाः प्रजा जनानां प्रीतिकारका प्रीतिभाजनाश्चासन्। तासु मध्ये देववत् पूज्या आसन्। तेषां शासने व्यवस्थायाञ्च नार्यः पतीनां हितैषिण्यः पतिव्रताश्चासन्। संस्कृतौ संस्कारे च महत्युन्नतिस्तदानीम् आसीत्। अन्नैः धनैः दुग्ध दधिश्च तत्कालीनेषु राज्ये सुशासने च सम्पन्नताम् आसीत्। नृपतयः परीक्षिताः आसन्। तेषां राज्ये भोजनस्य सुव्यवस्था आसीत्। प्रजा जनानां भद्रमासीत्। न हि कुत्रापि हाहाकारः शत्रूणां रोगाणां च अभावः दृश्यते स्म। प्रजाजनहिताय राजपुरुषा रात्रौ सततम् इतस्ततः विचरन्ति स्म। रोगाद्यनर्थ पराभीतिर्न ह्यासीत्। राजानः कठोर शासकाः आसन्। नास्ति चौर्भयं नास्ति काचिदप्यशान्तिः। तदानीं राष्ट्रे गावः दोग्धवत्यः वीराः युद्धे कौशलं प्रदर्श्य सततं राष्ट्रहिताय यतन्ते। प्रजाजनाः देवभक्ताः सर्वत्र सर्वैः सह मधुरभाषिणः सुखे निवसन्ति स्म। नैयासन् कुत्रापि वादविवादः हिंसा कटुता च। यथा उपनो नरमसि सूक्तेन वचसा वयं भद्रेण वचसां वयं वा वनादधिध्वनो गिरो न रिख्येम कदाचन। इदं जना उपसृत इति प्रथम मंत्रस्य पाठः। हरि ओम मा इदं जना उपसृत नरासंसस्तविख्याते षष्टिं सहस्रानवतिं चकौराम आरुषमे सुदध्महे। पदपाठः। इदं जना उपसृत नराशंस स्तविष्यते षष्टिं सहस्रानवतिं च कौरम आरुषमेषु दध्महे। हे जनाः सामान्य पुरुषाः उपसृत सावधानेन शृण्वन्तु। साधारणतया नराशंसः इंद्रादिदेवानां स्तविष्यते स्तुतिं कुर्वन्ति। हे कौरम, कौरम शब्दस्य अर्थः श्रेष्ठ जनः। हे श्रेष्ठ जनाः षष्टिं सहस्रानवतिं नवत्युत्तर षष्टिसहस्राणि संख्यापर्यन्तं वीराः अस्माकं पार्श्वे आसमन्तात् सर्वतः पूर्ण रूपेण दद्महे नियुक्ताः सन्ति। उष्ट्रा यस्य प्रवाहणो इति द्वितीय मंत्रस्य संहिता पाठः। हरि ओम मा उष्ट्रा यस्य प्रवाहणो बधूमन्तो द्विर्दश वर्ष्मारथस्य जिहीडते दिवा
ईसमाणा उपस्पृशः पदपाठः उष्ट्रा यश्च प्रवाहणो वधूमन्तो द्विर्दश वर्ष्मा रथस्य जिहीडते दिव ईसमाणा उपस्पृशः। हे जना, यस्य नृपस्य प्रवाहणः रथे द्विर्दश विंशति उष्टा क्रमेलकाः सन्ति ये रथं वहन्ति। वधूमन्तः शक्तयः पर्याप्त रूपेण येषां समीपे सन्ति। रथस्य तस्य प्रवाहण रथस्य वर्ष्मा शिरांसि दिवः द्विलोकम् उपस्पृशः स्पर्शं कर्तुम् ईसमाणाः इच्छन्ति। निश्चयेन दिवः द्विलोकं जिहीडते स्वर्गादपि स्वलोकमुन्नतरं कर्तुमिच्छन्ति। एष ईसायमामहे इति तृतीय मंत्रस्य पाठः। हरिः ओम मा एष ईसायमामहे शतं निष्कान्दसस्रजः त्रीणि शतान्यवर्तां सहस्रादश गोनां पदपाठः। एष ईशां मामहे शतं मा निष्कान्न दशस्रजः त्रीणि शतान् अवर्तां सहस्रादश गोनां। हे जनाः, एष पुरुषः मामहे मामह ऋषये शतं सत्संख्याकं निष्कान् सुवर्ण मुद्राः दश संख्यकानि स्वर्णहाराभूषणानि शतत्रयमश्वाः 10,000 गोनां गवां दक्षिणायां दत्तवान्। ते नृपाः दानशीलाः आसन्। वच्चस्व देव वच्चस्व इति चतुर्थ मंत्रस्य संहिता पाठः। वचस्वरेव वच्चस्व वृक्षेण पक्वे शकुनः नष्टे जिह्वा चर्चरीति क्षुरो न भुरिजोरिव पदपाठः। वच्चस्व रेभ वच्चस्व वृक्षेण पक्वे शकुनः नष्टे जिह्वार्चर्चरीति क्षुरः न भूरिजोः इव। हे स्तुतिकारकाः रेभ स्तुतिं वच्चस्व स्तुति परकानि गीतानि गायत। स्तुति काले जिह्वा मुखस्य जिह्वा शीघ्रं गतिना गच्छति। पक्वे फलानि पक्वे सति वृक्षाः तरवः वृक्षोपरि शकुनः पक्षिणः चञ्चुना निहन्ति। क्षुरः लौहक्षुरः भूरिजः वृक्षस्य फलमिव गच्छति। वृक्षाणां फलानि पक्वे सति खगाः यत्र तत्रतः आगत्य निवसन्ति। फलानि चञ्चुभिः कृतन्ति च। प्ररेभासो मनीषा इति पंचम मंत्रस्य संहिता पाठः। हरि ओम मा प्ररेभासो मनीषा वृषा गाव इवेरते आमोत पुत्रका एषा मामोत गा इवासते पदपाठः। प्ररेभासः मनीषा वृषा गाव इव एरते अमोतः पुत्रका एषाम् अमोत गा इवासते। हे रेभासः स्तुतिं कर्ता रहा बलशालिनः बलिवर्दाः समान रूपेण गतिशीलाः भवन्ति। येषाम् ईदृशीनां जनानाम् ओतगृहाणि अमितपुत्रकाः सुसन्ततयः गाः गावः धनानि च परिपूरितानि सन्ति। धान्य संपन्ना एते विद्यन्ते। प्ररेभ धीम
इति षष्ठमन्त्रस्य पाठः। हरि ओं मा प्रारेवोधिं भारस्व गोविदं वासुविदं मा देवत्रे मां वाचं श्रीणीशुर्नावीरस्तारं माम्। हे रेव, हे स्तोतारः इमानि स्तुतिवचनानि इमा एनां वाचं स्तुतिपरकवाचं देवत्रा देवसमीपं धीं बुद्धिं भरस्व स्तुतिं कुरुस्व। इसुना संधानकर्ता नरः इव यथा नरं रक्षति तद्वत् यूयं देवानां स्तुतिं कुरुतु। यथा येन गोविदं गवां गणैः परिपूर्णं वसुविदं धन धान्य संपन्न नराः देवस्तुतिना भवन्ति देवा वाण संधाता इव जनं रक्षन्ति धन धान्यादिकं च ददाति। राज्ञो विश्वजनीनस्य इति सप्तममन्त्रस्य संहिता पाठः। हरि ओं मा राज्ञो विश्वजनीनस्य यो देवमर्त्या आति वैश्वानरस्य सुष्टुतिमा सूनोता परीक्षिताः। पदपाठः। राज्ञो विश्वजनीनस्य यो देवमर्त्या आति वैश्वानरस्य सुष्टुतिमा सूनोता परीक्षिताः। हे जनाः, विश्वजनीनस्य सर्वहितकारिणः राज्ञः वैश्वानरस्य सर्वनरहितसाधकस्य परीक्षितः पूर्णरूपेण कृतपरोक्षस्य नृपस्य शोभन स्तुतयः गायत। यथा राजा नरेषु श्रेष्ठः देवतुल्यः देवसदृशः वर्तते तस्य सुष्टुतिं शोभन स्तुतयः आशुनोत् विधिवत् शृणुत इत्यर्थः। परिच्छिन्नः क्षेममकरोत् इति मन्त्रस्य पाठः। हरि ओं मा परिच्छिन्नः क्षेममकरोत् तम आसनमाचरन् कुलायन् कृण्वन् कौरव्यः पातिर्वदति जायया। पदपाठः। परिच्छिन्नः क्षेमम् अकरोत् तम् आसनं आचरन् कुलायन् कृण्वन् कौरव्यः पतिः वदति जायया। कौरव्यः कर्मशीला पुत्राः गृहस्योन्नतिं प्रापयन् कृण्वन् निर्माणं वृद्धिं वा कुर्वन् आसनं सिंहासनं तिष्ठन् परिच्छिन्नः क्षेमं कल्याणं विदधन् जायया स्त्रिया सह पतिर्वदति। शोभनः नृपः राज्यासने आसीनः राज्यस्य जनानां सततं हितकरम् उपकारं करोति। कतरत त आहराणि इति नवममन्त्रस्य पाठः। हरि ओं मा कातरत त आहराणि दादिमन्थां परिश्रुतं मां जायाः पातिं विपृच्छाति राष्ट्रे राज्ञः परीक्षिताः। पदपाठः। कातरत त आहराणि दादिमन्थां परिश्रुतं मा जायाः पातिं विपृच्छाति
राष्ट्रे राज्ञाः परीक्षिताः। परीक्षितः प्रजाहितचिन्तकस्य नृपस्य राष्ट्रे राज्ये देशे वा प्रजाजनाः शालिनाः सुखिनः सुसंस्कारिकाः निवसन्ति। जाया पत्नीः पतिं स्वामिनं विपृच्छति, विविध बहुप्रकारेण पृच्छति, कथयति भोजने कतरत कानि वस्तूनि दधिं दुग्ध निर्मित दधि मंथा दधि विकार भूतं छाछ इति भोजन वस्तु आहाराणि आनयामि। कीदृशं भोजनं भवता रोचते तादृशम् आनयामि। परीक्षितः राज्ञः राष्ट्रे जनाः संस्कारिणः सन्ति। अभिवश्वः प्रजिहीत इति दशम मंत्रस्य पाठः। हरिः ओम मा आविवस्वाः प्राजिहीते यावाः पक्वाः पाथो विलामां जानाः सा भद्रमेधाति राष्ट्रे राज्ञाः परीक्षिताः। पदपाठः। अभिवश्वः प्रजिहीते यवः पक्वः पथो विलम्मा जनः स भद्रम एधति राष्ट्रे राज्ञः परीक्षितः। हे जनाः, पक्वः सन् यवः यवधान्य विशेष यथा विलम उदरस्थले प्रजिहीते प्रकर्षेण पक्वे सति यवः भोजनं भूत्वा अभिवस्य उदरदरी गच्छति। तद्वत् परीक्षितस्य शोभन नृपस्य राष्ट्रे देशे जनाः साधारणापि जना भद्रं कल्याणम् एधति प्राप्नोति। सर्वे सुखेन निवसन्ति। राष्ट्रं धान्यैः सम्पन्नं भवति। इन्द्रः कारुम बुबुध इति एकादश मंत्रस्य पाठः। हरिः ओम मा इन्द्रः कारुम बुबुधादुत्तिष्ठ विचराजानां मामेदुग्रस्य चर्कृधि सर्वा इतते प्रीणादरिः। पदपाठः। इन्द्रः कारुम् अबुबुधत उत्तिष्ठ विचराः जनम् मम एदौग्रस्य चर्कृधि सर्वम् इतते प्रीणात् अरिः। इंद्र देव विशेषः इंद्रः कारुम् स्तुतिकर्तारं प्रियभक्तम् अबुबुधत वारं वारं कथयति स्म प्रेरयति स्म च राष्ट्रे जनम जनाः उत्तिष्ठ राष्ट्रहितं जाग्रत विचराः यत्र तत्र विचरन्तु राष्ट्रहिताय गच्छन्तु सन्नद्धा भवन्तु। उग्रस्य उग्रस्वभावस्य मम इन्द्रस्य सर्वं निखिलं चर्कृधि स्तुतयः कुरुत अरिः शत्रवः पीडा ददात मम वशे भवन्तु शत्रुतां त्यक्त्वा ममाधीना भवतु इत्यर्थः। इह गावः प्रजायध्वम् इति द्वादश मंत्रस्य पाठः। हरि ओम मा इह गावः प्रजायध्वमिहा स्वा इह पूरुषाः इहो सहस्र दक्षिणोऽपि पूषा निषीदति। पदपाठः। इह गावः
प्रजायध्वं मा इह अश्वाः इह पूरुषाः इह सहस्रदक्षिणाः अपि पूषा निषीदति। हे जनाः, इह अस्माकं राष्ट्रे शोभन नृपस्य राष्ट्रे वा गावः धेनवः बहुदुग्धदातृधेनवः प्रजायध्वं प्रजायन्ताम्। इह अस्माकं राष्ट्रे अश्वाः शीघ्रगामिनः भवन्तु जायताम् प्रजायध्वं प्रजायन्ताम्। इह अस्माकं राष्ट्रे पुरुषाः सामान्यजनाः प्रजायध्वं प्रकर्षेण जायन्ताम्। इह अस्माकं राष्ट्रे सहस्र दक्षिणः सहस्र संख्याकैरनुदानदाता पूषा देवः निषीदति निवसति। अतः अस्माकं राष्ट्रं भारतवर्षं विजयताम्। नेमा इन्द्र गावो इति त्रयोदश मंत्रस्य पाठः। हरि ओम मा नेमा इन्द्र गावो रीशान्ना मो आसां गोपरीरिषाता मासा मामित्रायुर्जाना इन्द्रमास्तेन ईशाता। पदपाठः द्रष्टव्यः। न इमा इन्द्र गावः रीशान्ना मा आसां गोपरीरिषाता मा आसां आमित्रायुः जानाः इन्द्रमास्तेन ईशाता। हे इंद्रः, भगवान इंद्र, इमाः एताः गावः धेनवः मा नहि रिशन् हिंसां न भवेत्। गावः सुरक्षिता सन्तु इत्यर्थः। आसां धेनूनां गोपः गोपालकारपि सुरक्षिता भवन्तु। हे इंद्र, आसां जनानां गवां च हिंसाकारकाः स्वामिनः मा भवन्तु। स्तेन मा नहि ईशन् चौरोपि स्वामी मा भवतु। हिंसकानां चौराणां चाधिकारे मा गच्छन्तु। उप नो नारामासि इति चतुर्दश मंत्रस्य पाठः। हरि ओम मा उपनो नरमसि सूक्तेन वचसा वयं भद्रेण वचसा वयं मां वनादधिध्वनो गिरो न रिखेम कदाचन। पदपाठः। उप नो न रामासि सूक्तेन वचसा वयं भद्रेण वचसा वयं मा वनात् आधि अध्वानो गिरो न रिखेम कदाचन। हे इंद्र, वयं भद्रेण कल्याणकारिणा सूक्तेन सूक्त मंत्र पाठेन रमसि मोदं प्राप्नुहि। वचसा वाण्या स्तुतिपरकेन वाक्येन वा रमसि त्वां वयं प्रसन्नं कुर्महे। भवान् नः अस्माकं गिरः वचांसि वनात् स्नेहेन शृणोतु। न कदापि गिरः वाण्यारिष्येम त्वं क्रोधाविभूतः मा भवतु। तथा नः अस्मान् कदापि विनाशकारको मा भवतु इति। विषय संग्रह। सूक्तेस्मिन् चतुर्दश ऋचाः सन्ति। बहवो गभीराः परमार्थतो
दार्शनिकाश्च विचारधाराः प्रसंगात् प्रस्फुटी भवन्ति। कुन्ताप सूक्तस्यास्य गूढ़ेषु मंत्रभागेषु पुरोहितः स्वसंसित ब्राह्मण यजमानानां वीर्यं बलं तथा च राष्ट्रं संसितं करोति तेषां शत्रुंश्च नाशयति। कुन्ताप सूक्तं विभिन्न आपद्भ्यो रक्षणार्थं सर्वविधाश्च आपद्भ्यो मुक्तये कल्याण प्राप्तये च वर्णितमस्ति। द्वादशाः यागस्य पृष्ठभागस्य षष्ठ दिने एतेषां मंत्राणां पाठः भवति। खिल नाम्ना प्रसिद्धम् इंद्रादिदेवानां प्रशंसायाम् एते मंत्राः पठिताः सन्ति। अस्य सूक्तस्य पठनेन ज्ञातं भवति यत् नृपतयः तत्कालीनाः सर्वविध संपन्नाः शक्तिशालिनः प्रजाहित चिन्तकाश्च आसन्। अस्मिन् पाठे अथर्ववेदस्य कुन्ताप सूक्तस्य आध्यात्मिकं सामाजिकं राजनैतिकं चाध्ययनं तथा च तत्रोपवर्णितानां ऐहिक आमुष्मिक लौकिक पारलौकिक फल दातॄणां विषयाणां च अध्ययनं भवता कृतम्। अग्रिमे पाठे भवान् अथर्ववेदस्य रात्रिसूक्तस्य अध्ययनं करिष्यति। धन्यवादः।